ॐ स्फटिकरजतवर्णं मौक्तिकीम् अक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे दर्शतमुरगकक्षं चन्द्रचूडं त्रिनेत्रं विदितविविधभूषं दक्षिणामूर्तिनीडे गणेशबटुकस्तुतारतिसहायकामान्विता स्मरारिवरविष्टरा कुसुमबाणबाणैर्युता अनङ्गकुसुमादिभिः परिवृता च सिद्धैस्त्रिभिः कदम्बवनमध्यगा त्रिपुरसुन्दरि पातु नः। पौर्णमासी शशधर इव यः प्रस्फुरन्निस्तरङ्गं चिद्व्योमस्वारनादौरुचिविसरलसद्बिन्दुवक्त्रोर्विमालम् आद्यस्पन्दस्वरूपी प्रथयति सकृदोङ्कारशुण्डक्रियादृक् दन्त्यास्योऽयं हठात्वः प्रदहतु दुरितं शक्तिजन्मा गणेशः। अनाद्यन्तो पराधीनस्वाधीनभुवनत्रयः जयत्यविरतो व्याप्तविश्वः कालो विनायकः। सर्वत्र प्रसिद्धोपदेशात् तस्य विचारः भवति स्म। शिवम जी, ये त्रिपाठी जी सन्ति किं? क्वचित् प्रस्थिता वा? जी स्वामी शरणा, अस्मि स्वामी शरणा। सर्वत्र प्रसिद्धोपदेशात् सर्वत्र इति पदस्य को अर्थः? सर्वत्र नाम सर्वत्र वेदान्तेषु, वेदान्तेषु स्पष्टलिङ्गावभासः, अस्पष्टलिङ्गावभासः, स्पष्टास्पष्टलिङ्गावभासः सर्वत्र एवं प्रसिद्धं वर्तते। प्रसिद्धत्वात् सर्वत्र प्रसिद्धोपदेशात्। नारायण। सर्वत्र प्रसिद्धोपदेशात्। प्रणन्ते स्वामी, ओम नमो नारायण। नारायण भगवान। स्वामी, अप्रैल मासस्य 25 तालिकायां आदि गोष्ठी सम्भाव्यते। शोभन अतिशोभन। तस्य एकदिवसीयः। एकदिवसीयः स्वामी। तस्य सर्वं विवरणं पुरस्कृत्य अहं भवन्तं दर्शयामि स्वामी। इदानीं किम् अस्ति, तत्र किमपि कार्यं चलति? न, बहुत स्वामी, बहुत। यद्वा अन्यत्र कस्मिंश्चित् कक्षे यत्र भाटके कर्तुं शक्यते। तदा भाटकम् अपेक्षितं मिलति, किमर्थं भाटकं तथा कुतः भवेत्? नै, भाटके तु वर्तते, मया पूर्वमेव धनं स्वीकृतम् अस्य कृते। जी। किमपि न्यूनं प्रदेयं। नै, तत् अन्यत् निमित्तं भवेत्। ततः अपि केचन प्रतिष्ठिता विद्वांसः आगच्छन्तु और शोभनं कार्यक्रमः चलेत्। यतोहि गतवर्षे अस्माभिः किमपि कर्तुं न शकितं। नहीं, भवता बहु कृतं स्वामी पद। नैवं नैव, गतवर्षे न अभूत्, तस्य पूर्वतरे वर्षे अभूत्। अच्छा, गतवर्षे न अभूत्, वर्षे किमपि न अभूत्। ओहो, गतवर्षे तु दत्तं, परन्तु करिष्यामः स्वामी पद, महता समारम्भेन करिष्यामः। अच्छा। जी, काम पिता। प्रणमन्ते स्वामी पाद। नारायण भगवन्, भवतां बहुकालात् दर्शनं भवति, क्वचित् व्यापृतः आसीत् इति प्रतीयते। स्वास्थ्यं समीचीनं वर्तते? जी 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 स्वामी पाद। अत्र विश्वविद्यालये काश्यामेव स्थितः। जी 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 स्वामी पाद। जी। आचार्य चरण कमलेभ्यो नमः। नारायण भगवान्। प्रणमन्ते स्वामी। नारायण। तत्र मनोमयत्वादि धर्मकौ। ईश्वरः जीवः वा इति, जीवः इति पूर्वपक्षः आसीत्, ईश्वरः वा इति द्वितीयः पक्षः आसीत्। तत्र जीव एव न परमेश्वरः इति प्राप्ते ब्रूमः परमेश्वर एव मनोमयत्वादि धर्मकः। तु अत्र अन्यत्र श्रुतिवाक्येभ्यः अप्राणो यमनो शुभ्र इत्यादिभिः क्रतुन्यायेन अपि तत्र अस्य जीवस्य निषेधः वर्तते क्रतुन्यायेन। स यत्क्रतुर्भवति इति अनेन श्री गुरुभ्यो नमः। नारायण। खलु शब्देन अच्छा इति अधीतम् अनिति जीवति इति अन् जायते जायत इति लम् अत्र the प्रत्ययः वर्तते। शान्त तज्जलानिति शान्तोपासीत इत्यस्मिन् ड प्रत्ययः वर्तते। जायत इति जं लीयत इति लम् और उभयत्र ड प्रत्ययः। तेन किं प्राप्यते? तज्जलं जलं जलान् तज्जलान् इति उपासीत। ड प्रत्ययः अनिति जीवति इति अन् क्वित् प्रत्ययः जलान् इति निम्नोन्नतवद् विशेषण समासः। तस्य तत् इति ब्रह्म परामर्शिना सर्वनाम्ना तत्तदुचित संबंधविदो पर्यवसायिनी संबंध सामान्ये षष्ठी समास इत्यभिप्रेत्य तज्जलानिति पदं व्याचष्टे ब्रह्मा इति उपासीत। ब्रह्म ब्रह्म खल्विदं ब्रह्म सर्वं खल्विदं ब्रह्म तज्जलानिति शान्त उपासीत इति सर्वकारणत्वेन उपास्यत्वे न उपदेशात् ब्रह्मणः। प्रसिद्धं खलु एतद् बहु भवन संकल्पादि प्रतिपादकेषु वेदान्तवाक्येषु। ननु ब्रह्मणः सर्वप्रपञ्च जनमादि कारणत्वेपि कथं सर्वप्रपञ्चात्मकत्वम्? अत्र प्रपञ्च कारणत्वे सति सति अपि सर्वप्रपञ्चात्मकत्वं तत्र विवादः आसीत्। तत्र नीलं घटः इत्यादिषु तत्र व्याप्तिपक्षः और व्यतिरेकपक्षः। घटनैल्यन्यायेन अयुतसिद्धिः ताद्रूप्यं युतसिद्धिर्व्यतिरेक इति उक्तं भवति। तो अस्य अनेन नाभेदस्ताद्रूप्यं वा भेदो व्यतिरेकः। न वा भेदो व्यतिरेकः। न अभेदस्ताद्रूप्यं न वा भेदो व्यतिरेकः। व्यतिरेकः अभेदः न भवति, ताद्रूप्यं न भवति और न वा भेदो व्यतिरेकः अपि भेदः व्यतिरेकः न भवति। किन्तु घटनैल्यन्यायेन अयुतसिद्धिः ताद्रूप्यं युतसिद्धि व्यतिरेक इति उक्तं भवति। ननु तथापि चित्शक्तिपरिणामस्य प्रपञ्चस्य चित्शक्त्यैव अपृथक् सिद्धः स्यात् न तु परमेश्वरेण इति आशङ्क्य चित्शक्तेः परमेश्वरा पृथक् सिद्धत्वात् कार्यस्य तदात्मकस्य प्रपञ्चस्यापि तदपृथक् सिद्धि इत्यभिप्रेत्य चित्शक्तेः परमेश्वरात् पृथक् सिद्धौ प्रमाणम् आह। तो व्याप्तिः तस्मात् तस्य कारणत्वे सति अपि तादात्म्यं न भवति। प्रपञ्चकारणत्वे सति अपि प्रपञ्चे प्रपञ्च सर्व प्रपञ्चात्मकत्वं न सिद्ध्यति इति पूर्वपक्षः। अत एव भगवत् तत्र महेश्वरः शक्तिमान् नित्ययोगे मतुप नित्य अनपायी शक्तिकः। अत एव भगवती शक्तिः शक्तिमदीश्वरस्वरूपाद् व्यतिरेकं पृथक् सिद्धिं न वाञ्छति नानुमन्यते। तु तत्र वादिना प्रत्याक्षिप्तं तु तत्र शक्तिः एव जगत्कारणं, जगतः सार्वात्म्यं शक्तिरेव स्यात् परमेश्वरस्य न हि। उभयोः अविनाभावात् शक्तिरेव परमेश्वरस्य यदि शक्तिः चित्शक्तेः जगत्कारणत्वे सार्वात्म्ये सति तत्तु महेश्वरस्यापि अञ्जसैव जगत्कारणत्वम् और सार्वात्मत्वं सिद्ध्यति। किन्तु चन्द्रचन्द्रिका न्यायेन ब्रह्म पृथक् सिद्धैव भवति। विष्णुपुराणेऽपि एवम् उक्तं। तत्र विष्णुपुराणे कौरवपुराणवचनेभ्यः तस्य ब्रह्मविष्णुवादीनां शक्तीनां मध्ये उत्कर्षस्य ब्रह्मापेक्षया परत्वस्य च उक्ते यः अस्माभिः एतावता इति पर्यन्तम् अधीतमासीत्। सर्वासामेव शक्तीनां ब्रह्मविष्णुशिवात्मकाः प्रधानांशा स्मृता देवा शक्तयः परमात्मनः आभ्यः परस्ताद् भगवान् परमात्मा सनातनः गीयते सर्वशक्त्यात्मा शूलपाणिर्महेश्वरः इति कूर्मपुराणवचन ऐकार्थ्यात्। गीयते सर्वशक्त्यात्मा शूलपाणिर्महेश्वरः इति अस्य पूर्वम् अपि प्रथमेऽध्याये अपि उदाहरितम् अनेन श्रीकण्ठाचार्य। शक्तिराद्यायाः मुख्यसिद्ध्यायाः शक्तेर् आद्यः उन्मेषः प्रज्ञा च तस्मात् प्रसदा पुराणी इति प्रसिद्धः। पृथिवी अद्व्यपृथिवी इति श्रवणात् तत्त्वेषु चरमकार्यभूता भूमिः इति चरमकार्यभूता भूमिः इत्युक्ते चरमकार्यः तत्र अनेन किम् उपमन्युना अपि उपमन्युना किं नाम नन्दिकेश्वरेण कारिकायां लण इति पृथक् अस्य पार्थक्ये हेतुः प्रोक्तं चरमकार्यत्वात् उत्कृष्टत्वात् सर्वाधारत्वात् लण इति प्रत्याहारः हयवरट् इत्यस्मात् पृथक् एव स्थापितम्। नो चेत् चन्द्रगोमिन् प्रभृतिभ्यः हयवरलण इति एक एव प्रत्याहारे सर्वं समाविष्टम्। यतोहि पञ्चभूतानां एकस्मिन्नेव प्रत्याहारे समावेशः कृतं। तत्र चरमकार्यत्वात् सर्वाधारत्वात् सर्वोत्कृष्टत्वात् पृथ्वीतत्त्वस्य पृथक् एव गणना भवति। इहापि तद्वदेव चरमकार्यभूता भूमिः तत्र मृदा कुम्भादिकं यथा इति अनेन मृदघटन्यायेन शक्तिकार्यस्य कृत्स्नस्यापि प्रपञ्चस्य परमेश्वरा आ पृथिवी सिद्धिः दर्शिता। परमेश्वर अपृथक् सिद्धिर्दर्शिता प्रपञ्चस्य। एवं सकल प्रपञ्चाकार परिणामिनी परमाकाश परमानन्द रूपा पराशक्तिः अपृथक् भावेन परब्रह्माश्रिता इति दर्शितम्। तत्र कथम् एवं भूता परब्रह्मा सा यदद्वैत ब्रह्म इति इदं भाव तद्योऽयं बहिर्धा पुरुषादाकाश आनन्दो ब्रह्म इत्यादि श्रुतिषु ब्रह्म इति व्यपदिश्यत इति आकांक्षायां परब्रह्मणः परब्रह्मत्वं सर्वज्ञत्वकारणत्वादि उपलक्षितं ज्ञानक्रियाशक्त्यादि अनन्ताकार विजृम्भणशालिन्यां तस्यामेव आयत्तम् इति अन्तरङ्गत्वेन अभेद उपचारात् सापि तथा व्यपदिश्यत इति प्रदर्शयितुं तस्या एव ज्ञानशक्त्याः ज्ञानक्रिया शक्त्यादि अनन्तशक्तिरूपत्वे प्रदेशान्तरस्थं वायुसंहितावचनम् उदाहृत्य परा इति परास्य शक्ति विविधैव श्रूयते स्वाभाविकी ज्ञानबलक्रिया च। अत्र स्वाभाविकी ज्ञान परास्य शक्तिर्विविधैव श्रूयते श्वेताश्वतर वाक्यम् अत्र अत्यधिकम् आद्रियते। श्रीकण्ठाचार्यः उपोद्घाते अप्पय्यदीक्षितमते श्रीकण्ठाचार्यः श्वेताचार्यम् आरभ्य 20तमः आसीत्। 20तमः एव अन्यः कश्चित् 20तमः वा। एषाम् एभ्यः प्रमाणत्वेन श्वेताश्वतरश्रुतयः एव प्रायशः उदाह्रियन्ते। परास्य शक्तिः विविधैव श्रूयते स्वाभाविकी ज्ञानबलक्रिया च। अस्य तु शैवपरिभाषायाः उपजीव्यम् एतत्। शैवपरिभाषायां महत्शास्त्रार्थः प्रवृत्तं यत् का शक्तिः। ये पञ्चधा विभक्ता सा वामा ज्येष्ठा रौद्री क्रिया यद्वा ज्ञानेच्छा क्रिया चित्परा इत्यादीनाम् अन्योन्य अभेदः वर्तते, यद्वा सर्वापि शक्तयः भिन्ना, तासां च परमेश्वर अविनाभावभूतया स्वातन्त्र्यशक्त्या ऐक्यं वा पार्थक्यं वा, स्वातन्त्र्यशक्तेः परमेश्वरेण ऐक्यं वा भेदः वा इति तत्र महता विस्तरेण प्रतिपादितम्। आगमत्वात् तत्र बहु तत्र केवलं गुरूणां क्रमः, गुरुणा यत् स्वीकृतं यद्वा प्रतिपादितं तदैव यथावत् स्वीक्रियते, तत्र बहु तरकारिव्यापारः न भवति। अत एव अस्य परमेश्वरस्य इहापि अस्य परमेश्वरस्य विविधाकारविजृम्भणक्षमा परा उत्कृष्टा प्रबोधानन्दरूपिणी प्रकृष्टो बोधः प्रकाशः समन्तात् प्रकाशमानः परमाकाशः आनन्दः स एको ब्रह्मण आनन्द इत्युक्तो निरतिशयानन्दः तद्रूपिणी शक्तिर्वस्तुता एका एव सती ज्ञातव्या इष्टव्य कर्तव्य स्रष्टव्य पालनीय संहार्य बद्धव्य अनुग्राह्यादि प्रतियोगी भेदात् ज्ञानेच्छा क्रिया सृष्टि पालन संहार तिरोधान अनुग्रह शक्त्यादि अनन्ताकारेण भावति। एतो बहुधा इति पदस्य एकास्य शक्तिः परास्य शक्तिः विविधैव श्रूयते। विविधा तत्र पञ्चक्रियाकारित्वं पञ्चधा और तेषाम् अवान्तरभेदानुद्दिश्य एका सती बहुघोषो व्युच्छस्य जीर्णापं जनयसि सर्वमन्यत् इति श्रुतिः। एका श्रुति बहुधा उषा बहुधोषो व्युच्छस्य जीर्णापं जनयसि सर्वम् अन्यत् इति श्रुतिः। एकैकैव भानोः प्रभा तदपृथक् सिद्धाः मण्डलरूपेण एतावता चन्द्रचन्द्रिकान्यायः प्रचलति। चन्द्रचन्द्रिकान्यायेन चन्द्रिका यथा चन्द्रमसः पृथक् न भवन्ति, एवमेव शक्तिः शक्तिमता अविनाभावभूता। अतएव परमेश्वरस्य प्रपंच कारणत्वं और प्रपंच सारवात्म्यं न व्यभिचरति। प्रपंच सारवात्म्ये कापि बाधा नैव आयाति। मण्डलरूपेण त्रैलोक्यं व्याप्य स्थिता द्रावणीय शोषणीय दहनीय जतु जल तूलादि प्रतियोगी भेदात् द्रावण शोषण दाहता अपस्फोट शक्त्यादि अनन्ताकारेण विभतिष्यति तदवदित्यर्थः। यत्र बहुधा एका परास्य शक्तिः बहुधैव श्रूयते। बहुधा इति पदे नानात्वम् इत्यनेन किम् अभिप्रेतम्? अस्य उपोद्बलकत्वेन एका श्रुतिः उदाह्रियते। तस्य एका सती बहुधोषो व्युच्छस्य जीर्णा त्वं जरयसि सर्वमन्यत् एकैव भानुः। अत्र अर्धे मूलश्रुतिम् उदाहरति परास्य। अत्र शक्ति इति एकवचनाद् औपाधिकं विविधत्वम् इति स्पष्टम्। शक्तिः परास्य शक्तिः विविधैव श्रूयते। तत्र विविधा वैविध्ये सतीपि ऐक्यं। तत्र आगमान्तरे वैविध्यं शक्तेर्वैविध्यं वस्तुतः एकायाः एव शक्तेः वैविध्यं वर्तते। अत एव तत्रापि नास्ति भेदाग्रहः। एतद् औपाधिकम् एव विधिवत्तम् एव एक एव रुद्र इति श्रुतिषु उच्यते। तत्र यथा शक्तिः तथैव शिवः, अत एव श्रुतिः एक एव रुद्रः न द्वितीयाय तस्थुः इति आशयेन उदाहरति। एक एव रुद्रो न द्वितीयाय तस्थुः य इमान् लोकान् ईशत ईशनीभिः इत्यादयश्च परब्रह्मणः स्वाभाविक अनंत जगत जनन शासन पालन शक्ति मत्वं श्रुतयो वदन्ति। शोभनम्। जी स्वामी चरणं। ये अच्छा अद्य न सन्ति। कुत्रचित् बहिर्वर्तते शिवमुनिवाद। अच्छा, शिवमुनि महाभागः क्वचित् बहिरेव स्थितः। सकल चिदचित प्रपंच एव महाविभूतिः परब्रह्मणः महदैश्वर्यम्। तत्र अवलोक्यतां गीतासु भगवता किम् उच्यते? पश्य मे योगमैश्वरम् अहं तेषु न ते मयि, अहं तेषु न ते मयि। येषु नानासु सत्सु चिदचित् प्रपञ्च एव महाभूति परब्रह्मणः महदैश्वर्यं महासंविदिति महदशत् स्वसंविदादिषु त्रिषु अपि सम्बध्यते, ततश्च तस्य भासा सर्वमिदं विभाति इति श्रुतेः सकलप्रपञ्चावभासकमहासंविदरूपा एतस्यैव आनन्दस्य अन्यानि भूतानि मात्रामुपजीवन्ति इति श्रुतेः सकलप्रपञ्चवैषयिकानन्दशीकर निकरसमुद्रायमाण परमानन्दरूपा एतस्यैव आनन्दस्य भूतानि मात्रां। तत्र निरतिशय आनन्द इत्यस्य यत्र सृक्चन्दनवनितादि विषयेन्द्रिय सन्निकर्षजन्य आनन्दस्य सीकरमात्रत्वम् इति उक्तम्। तर्हि आगमिकानां पक्षे अतीव फलगुत्वात् विषयानन्दस्य परमानन्दस्य आवारकत्वं न भवति। यथा साधारणतया जनेषु एवमेव प्रसिद्धं यत् यथा काम का राम नहीं जहाँ राम नहीं काम, किन्तु आगमिकानां मते विषयेन्द्रियसुखस्य अतीव तुच्छत्वात् परमानन्दस्य केवलं सीकरमात्रत्वात् तस्य आवारकत्वं न भवति। एकेन बिन्दुना कदाचित् समुद्रस्य आवारकत्वं बिन्दोः समुद्रस्य तत्र समुद्रः अपि कीदृशः सकल प्रपंच विषय वैषयिक आनंद शीकर निकर समुद्रायमाण परमानंद रूपस्य समुद्रस्य एक आनंद सीकरस्य आवारकत्वं न भवति। तां हि तथा हि तां समाश्रित्य सन्तो अन्ये सा स्वतःसतीति शिवशास्त्रोक्तरीत्या घटस्सन् पटस्सन् इत्यादि रूपेण सर्वप्रपञ्चानुविद्ध महासत्तारूपा च इत्यर्थः। ननु स्वरूपं च गुणश्च इति कथमभिन्नत्वेन गुणैकरूपत्वादित्याशङ्क्याह तद्व्यतिरेकेण स्वरूपं च गुणश्च भवति परब्रह्मणः शिवस्य स्वरूपं च गुणश्च भवति शक्तिः। तो तद्व्यतिरेकेण परब्रह्मणः एकस्यैव तस्य एकस्मिन्नेव स्वरूपं च गुणश्च इति कथम् अभिन्नत्वेन गुणैकरूपत्वादित्याशङ्क्याह तद्व्यतिरेकेण परब्रह्मणः सर्वज्ञत्वस्य सर्वशक्तित्ववत् सर्वशक्तित्व सर्वकारणत्व सर्वनियन्त्रित्व सर्वोपास्यत्व सर्वानुग्राहकत्व सर्वपुरुषार्थ हेतुत्वादिकं सर्वगतत्वं च न संभवति। अतएव परब्रह्मणः स्वरूपम् अपि भवति और गुणं च भवति, गुणश्च भवति। किंच महेश्वर शिव महादेव रुद्रादि परमाख्यानाम् अविधेयत्वं च न संभवति। तो तत्र किंच महेश्वर शिव महादेव रुद्रादि परमाख्यानाम् अभिधेयत्वं च न सिद्ध्यति। तथा च सर्वचिदचित् प्रपंच शरीर विशिष्टं ब्रह्म सर्वशब्दवाच्यम्। ये सर्व सार्वात्म्यं सर्वत्वं महेश्वर शिव महादेव रुद्रादि परमाख्यानाम् अविधेयत्वं च सार्वात्म्यम् इति न सिद्ध्यति। किन्तु परब्रह्मरूपस्य परब्रह्मणः शिवस्य परमेश्वरस्य परब्रह्मरूपस्य परमेश्वरस्य एव सिद्ध्यति। परमेश्वरस्य एव सार्वात्म्यं सिद्ध्यति। ननु स्वरूपं च गुणश्च जातं ब्रह्म हि स्वमात्र प्रकाशज्ञप्तिरूपं निर्विकारं तस्य सर्वज्ञत्व सर्वकारणत्वादि शक्ति अपेक्षम् इत्यर्थः सर्वगतत्वं। ब्रह्म हि स्वमात्र प्रकाशज्ञप्तिरूपं निर्विकारं तस्य सर्वज्ञत्व सर्वकारणत्वादिकं शक्ति अपेक्षम् इत्यर्थः। परमेश्वरः स्वयमेव संविदाकारः सुप्रकाशात्मा कथं न भवति? शक्तिः परमेश्वरस्य किमपेक्षम्? शक्त्याः यदि परमेश्वरः स्वयं शक्तिः, तत्र शक्तिं विनापि परमेश्वरः सर्वज्ञः सर्वकारणः कथं न भवति? तो इत्युक्तं निर्विकारस्य स्वमात्र प्रकाशज्ञप्तिरूपं निर्विकारं तु तस्य सर्वज्ञत्व सर्वकारणत्वादि शक्त्यपेक्षत्वं सर्वगतत्वं सर्वव्यापकत्वं तत्सर्वं। शक्तिसाहाय्येनैव भवति। तदा तदपि व्यापकस्वभावशक्त्या आयत्तम्। एवं प्रभारूपायाः शक्तेर्व्यापकत्वाभावे प्रभावतः परब्रह्मणः तामतिलङ्घ्य देशान्तरव्यापनायोगः। तो प्रभारूपाया शक्तिः व्यापकत्वा, यद्यपि प्रभारूपा शक्तिः तत्र सृष्टेः पूर्वं प्रपञ्चं व्याप्तुं न शक्नोति, तस्याः व्याप्तकत्वाभावेऽपि प्रभावतः परब्रह्मणः तां शक्तिम् अतिलङ्घ्य देशान्तरव्यापनायोगाः। तो तां शक्तिं, यतोहि व्याप्तिव्यापकभावः शक्त्यान्तर्गत, तर्हि आदौ समनायां, तदनन्तरम् उन्मनायां, तदनन्तरं व्यापिनी कलायां भवति शक्तेः व्याप्यव्यापकभावः। व्याप्यव्यापकभावम् अतिलङ्घ्य ततः परब्रह्मणः देशान्तरव्यापनं न सम्भवति। यद्वा सर्वगतत्वं सर्वत्र गतिमत्वम्। तत्र सर्वगः, अत्र सर्वगः इति पदेन सर्वव्यापकत्वं व्याख्यातं, सर्वात्मत्वम् अपि व्याख्यातम्। अपरः सर्वगतत्वं, सर्वत्र प्रतिहत गतिः परमेश्वरस्य भवति। अत एव गत्यर्थधातुम् अनुसृत्य तत्र सर्वव्यापकं सर्वगतं, सर्वगतत्वं सर्वव्यापकं सर्वगतत्वं सर्वत्र गतिमत्वम्। प्रसिद्धं हि पूजायाम् आवाहनविसर्जनकालयो हृदयद्वादशान्तादिस्थानेषु गतिमत्वं परब्रह्मणः शिवस्य कामिकादिवचनेषु। कामिकागमे परब्रह्मणः गतिः तत्र मूलकन्दनाभि हृदयकण्ठतालु भ्रूमध्यललाट द्वादश भ्रूमध्यललाट द्वादश भ्रूमध्यललाट सहस्रार द्वादशान्तादिस्थानेषु तत्तद्भूमिकासु परमेश्वरस्य गतिर्भवति। अत एव परमेश्वरस्य सर्वत्र गतिमत्वात् सर्वगतत्वम्। प्रसिद्धं च भक्तान् विवक्षया तत्र तत्र गतिमत्वं पिनाकं बिभ्रदागहि इति श्रुतिषु। पिनाकं बिभ्रदागहि क्व वर्तते भविवटजी? परमे वृक्षरायुधन्निधाय कृत्तिं वसान किं स्मर्यते रुद्र्या पिनाकं बिभ्रदागहि। भगवान् रुद्रः भक्तानां रक्षणार्थं तत्र भवति। परमे वृक्षायुधन्निधाय कृत्तिं वसान आचर पिनाकं बिभ्रदागहि। एनं मन्त्रं कः? श्रीकण्ठाचार्य अप्पय्यदीक्षितः एनं मन्त्रम् उदाहरति। परमेश्वरस्य सर्वगतिमत्वं साधयितुं वेदादिमन्त्रं पिनाकं बिभ्रदागहि इत्यादि श्रुतिषु। परमे वृक्षवायुधन्निधाय, यथा चाराः वीराः, ये इदानीं किं भवति, कमाण्डो इति पदवाच्याः ये भवन्ति रौद्राः, ते क्वचित् ग्रामादिषु यत्र किमपि विप्लावितव्यं तत्र गत्वा आयुधादीनि वृक्षे गोपायन्ति और साधुवेषं धृत्वा विचरणं कुर्वन्ति। क्व तत्र क्व प्रहारादिकं कुत्र करणीयम् इति विचारयन्ति और रात्रौ तम् आदाय ते परमे वृक्षायुधं निधाय। परमवृक्षः भवति श्मशाने एकः वृक्षः, पितृवने यस्मिन् पितृवने एक एव वृक्षः भवति, तस्य नाम भवति परमे वृक्ष। तो परमे आयुधं निधाय, तस्मिन् आयुधं निधाय, परमे वृक्ष आयुधं निधाय कृत्तिं वसान, ये साधु और तापस रूपं धृत्वा कृत्यादिकं धारयित्वा पिनाकं बिभ्रदागहि, भक्तानां रक्षणार्थं पिनाकं बिभ्रदागहि, अर्थात् परमेश्वरस्य अपि भक्तात् अनुग्रहादि केनापि अन्यतमेन प्रयोजनेन सर्वत्र गतिमत्वं सूच्यते। तेन परमेश्वरः सर्वगतः। तो परब्रह्म अद्य पूजायां प्रसिद्धं भक्तानुजिगृक्षया सर्वमिदं सतो गतिरहितस्य शक्तिपरिणाम विशेषोपाधिकम् अचिन्त्य शक्तियोगात् स्वाभाविकम् इव समर्थनीयम्। तत्र सर्वगस्य शिवस्य इह कथम् आवाहनं? जो कामिकागमे शिवपूजा विधाने परमेश्वरस्य एकस्तु सर्वगतत्वं सर्वव्यापकं सर्वत्र पूर्णत्वं भाव्यते। चलित्वा यास्यते पुत्र सर्वं शिवमयं जगत्, सर्वं शिवेन पूर्णं। एकः भाव्यते। द्वितीयः भाव्यते शिवः यं यं रूपं बिभर्तु कामः तं तं रूपं प्राप्नोति अञ्जसैव। तो तत्र सर्वत्र गतिः शीलत्वात् परमेश्वरः सर्वगः। एको अर्थः। अपरः सर्वगतः सर्वव्यापकः, अर्थात् प्रपञ्चं प्रपञ्चकारणत्वेन प्रपञ्चम् उत्पाद्य तम् अधिष्ठाय सर्वव्यापकः। शोभनं बॉबी। जी स्वामी चरणम। अच्छा, तो प्रसिद्धं च भक्तानुग्रह। अत एव कामिके सर्वगस्य शिवस्यैव कथम् आवाहनं प्रभो यद्यावाहनमिष्टं स्यात् सर्वगत्वं विहन्यते। तो अत्र सर्वगत्वम् और सर्वव्यापकत्वम् उभयोः किञ्चित् भेदः वर्तते, विरोधः वर्तते। पूर्णस्यावाहनं कुत्र सर्वाधारस्य चासनम्। ये परापूजा नाम एकः ग्रन्थः वर्तते, शङ्कराचार्य शङ्करभगवत्पूज्यपादानां कृतिः। तत्र पूर्णस्यावाहनं कुत्र, पूर्णस्य भगवतः कस्मिंश्चित् देशे यत्र न्यूनातिरेकः स्यात् तत्रैव तु आवाहनं भविष्यति। सर्वव्यापकस्य आवाहनं न क्रियते। पूर्णसर्वाधारस्य चासनं, सर्वाधारस्य यथा ये अस्मिन् चिदचन्द्रिकायां निराश्रयः निराधारः सर्वाधारः, तस्य पुनः आसनादिकं न उपयुक्तम्। अत एव तत्र प्रोक्तम् आसनादिषु तत्तत् रूपं बिभर्ति। आवाहनादिनिमित्तेन भगवतः किम् उपासकानां कार्यार्थं ब्रह्मणः रूपकल्पना। तो ये प्रायशः अस्य अर्थः जनेभ्यः अन्यथा ऊह्यते। ब्रह्मणः रूपकल्पना नाम ब्रह्मणः जनाः अभ्युपासीनाः ब्रह्मणः सगुणसाकाररूपं कल्पयित्वा तत्र ध्यानोपासनादि कुर्वन्ति। तन्न परमेश्वर एव तत्तत् सगुणसाकाररूपं आदधाति स्वीकरोति। तद्वत् इहापि सर्वगतः सर्वप्रपञ्च प्रपञ्च सार्वात्म्यं प्राप्तः सार्वात्म्यभावः सन्नपि परमेश्वरः कस्मिंश्चित् प्रपञ्चैकदेशे तत्तद्रूपं बिभर्ति इति सर्वगतः सर्वत्र गतिमत्वम् इत्यस्य अर्थः। इति पृष्ठतः ऋषीन् प्रति परमेश्वरेण आमूलाग्रस्थितस्याग्नेः अभिव्यक्तिर्यथातरौ तद्वदेकत्रचित् शक्तिर्व्यापकस्य न बाध्यते। तरौ वृक्षे अरण्याम् अरण्यकाष्ठे मूलम् अग्निः सर्वव्यापकः, तद्वत् अग्निः वृक्षस्य पादमूलम् आरभ्य तस्य पर्णपर्यन्तम् अग्निः सर्वं व्याप्नोति वृक्षस्य। किन्तु तत्र निर्मथनादिभिः तस्य अरण्यकाष्ठं निर्माय तस्य निर्वधनेन अग्निः आविर्भवति, आविष्क्रियते। तो तद्वत् एव तद्वद् एकत्र शक्तिर्व्यापकस्य न बाध्यते इत्येकं पक्षम् उक्त्वा पुनः पक्षद्वयम् उक्तं यथात्मनः तदनुद्वारा स्यातां गमागमौ तद्वद् मन्त्रतनुद्वारा शिवस्येष्टौ गमागमौ। तो एकः पक्षः तु शिवस्य सर्वव्यापकत्वात् आब्रह्माण्ड आपातालनवस्खलान्त भुवन ब्रह्माण्डमाविस्फुरज्योतिः स्फटिकलिङ्गमौलिविलसत् पूर्णेन्दवान्तामृतै वर्तते। एकः ध्यानश्लोकं भवि जानाति? जी स्वामी चरणम। अस्तोकाप्लुतवेगमीश मनिषं रुद्रानुवाकान् जपन् ध्यायेत् ईप्सितसिद्धये ध्रुवपदं विप्रो विषिञ्चेत्स्यौ। ब्रह्मणः सर्वव्यापकत्वम् अनुसन्दधन् ब्राह्मणः रुद्राभिषेकं कुर्युः। एवम् एकः पक्षः। द्वितीयः पक्षः स्थण्डिले लिङ्गे इत्यादौ आवाहनादिमुद्रा प्रदर्शनम् आवाहिता व स्थापिता व सम्मुखो भव सन्निरुद्धो भव अमुढ्यतो भव तत्पाद्य अर्घ्य आचमानादिदानेन तत्र शिवम् आवाह्य तस्य अर्चना क्रियते। तो उभयत्रापि शिवस्य सर्वव्यापकत्वे बाधा नैवाया। सतनुस्तनुभिन्नो वा सर्वसर्ग सर्वकृत सर्वगः शिवः इति अतस्तस्य गतिमत्वम् अपि शक्यदेनम् एव समर्थनीयम् इति भावः। तदा परमेश्वरस्य निस्तरङ्गत्वात् पूर्णत्वात् तस्मिन् क्वचित् न्यूनातिरेक तस्य परमेश्वरी क्वचित् आधाराधेयत्वं न भवति, तस्य सर्वव्यापकत्वात्। अत एव शक्ति अवच्छिन्नस्य शिवस्य एव क्वचित् गत्यादिकं सम्भवति। अविधेयत्वं चेति नामप्रवृत्तिनिमित्तगुणानां शक्त्यधीनत्वात् इति भाव। एवं परब्रह्मणः सकलचेतनाचेतन वैलक्षण्य प्रयोजक षडङ्ग दश व्ययादि निखिल मंगल गुण निर्वाहिका शक्तिः। षडङ्ग दश अव्ययादि निखिल मंगल गुण निर्वाहिका शक्तिः। अतः ताम् अनपेक्ष परब्रह्मणः स्वरूपम् इत्येव वक्तुं नार्हम् इति अभिप्रेत्य प्राक् स्वरूपं च इति उक्तम्। तथैव वेदान्तेषु अपि तदैक्योपदेश इति तात्पर्यम्। अत्र शङ्का क्रियते, ननु उक्तरीत्या ब्रह्मणः स्वा पृथक् सिद्धशक्तिपरिणामभूत सर्वप्रपञ्चजन्मादिकारणत्वहेतुना तदपृथक् सिद्धिमात्रं न सिद्ध्यति, न तु सर्वात्मत्वम्। ब्रह्मणः अपृथग्भूता शक्तिः, शक्त्या प्रपञ्च शक्तेः प्रपञ्चकारणशक्त्याः शक्तेः प्रपञ्चकारणत्वं, प्रपञ्चकारणत्वे सर्वव्यापकत्वमपि, तो तत्तु शक्तेरेव प्रपञ्चकारणत्वम् और सार्वात्म्यम् अत्र प्रतिपाद्यते। शिवस्य परब्रह्मणः तत् कथं सिद्ध्यति? तत् पुनः शङ्काम् उत्थाप्य श्वः अस्य समाधानम् अध्येष्यामः। किञ्चित् स्थितिविवरण चन्द्रिका अवलोक्यते। भवि ह्यः नागतः पाठे। जी स्वामी चरणं, मार्गे अस्ति। मार्गे आसीत्, इदानीं मार्गे वर्तते? न, इदानीं समये तु छात्रावास मध्ये। अच्छा, तो अत्र अवलोक्यताम्। भूमा त्वेव विजिज्ञासक्तव्यो यो वै भूमा तत्सुखम्। यास्माभिः अधीतं निर्निकेतमहिमा निराकृति तावको यमवभासनक्रमः स्वस्थशक्तिविसरत्समाहितो यत्र शक्तिनिभवों वजृम्भते। एवं तव अवभासनक्रमः कीदृशः? निर्निकेतमहिमा निराकृतिः तावको अयम् अवभासनक्रमः स्वस्थशक्तिविसरत्समाहितो, यत्र स्वस्थशक्तिः स्वः अर्थात् तत्र किं प्रोक्तं भगवता सौन्दर्यलहर्यां? शरीरं त्वं शम्भो शशिमिहिरवक्षोरुहयुगम्। तो स्वस्मिन् स्थिता शक्तिः शिवे नवीनाभावभूता या शक्तिः तस्य विसरत्, ततः शिक्षोन्मेषादिविधौ यत् प्रसरः भवति तत्र समाहितो यत्र शक्तिनिवः शक्तिकदम्बः विजृम्भते, शक्तिकदम्बानां शक्तिसमूहस्य यत्र प्रथनं भवति, यस्य प्रसरः भवति, तदेव तव अवभासनक्रमः। ह्यः अस्य विचारः जातः। अद्य भौमात्वेव विजिज्ञासितव्यो यो वै भौमा तत्सुखं यदल्पं तन्मर्त्यं। तर्हि एव प्रोक्तम् अल्पं तत्र किमपि परिच्छेद देशकालवस्तु परिच्छेदसहितस्य मर्त्यत्वं तत्र आनन्द्यं न भवति। तो स्वस्थशक्तिविसरत् समाहितः यत्र शक्तिनवः विजृम्भते तावत् अयं तव अम्ब तव अवभासनक्रमः। तो स्वरावभासकत्वम् अपि तत्र अपेक्ष्यते कि स्वसंविदाकारतया यत् भगवत्यावस्थितिर्भवति तत्र तु विसरः न भवति। निस्तरङ्गः शिवादिवत् शिवाविना भावेन भगवती तिष्ठति, किन्तु तत्र विसरत्क्रमः भवति भगवत्याः धर्मधर्मिणोरभेदेन तत्र महिमा इति अवभासनक्रमः एवं विधः भवति। अनादौ वर्णमातृका चक्रे अकारादिभिः क्षकारान्तेरवर्णैः अक्षचक्रं भवति। अत्र अक्षचक्रम् अकारम् आरभ्य क्षकारपर्यन्तानाम् अक्षचक्रम् अक्षमाला भवति। तो अनादौ वर्णमातृका चक्रे अत्रापि मातृकावर्णानाम् अनादित्वम् एव स्वीक्रियते, यतोहि येषाम् आगमिकानां परम्परा। उपवर्षाचार्यम् आरभ्य, उपवर्षाचार्याः स्वयम्, उपवर्षाचार्य पाणिनेरपि गुरुः, पाणिनेः गुरुः भगवान् उपवर्षाचार्यः अपि वर्णस्फोटवादी आसीत्। तो वर्णमातृका चक्राः, चक्रे अकारादिक्षकारान्तैः वर्णैः अक्षचक्रं भवति। तत्र अक्षचक्रम् एषाम् अवयवानां मातृकाक्षराणाम् अक्षरं तत्र शब्दगत्या एव अक्षरत्वं नाम अनादित्वं, यद्यदनादि तत् तत् अनन्तं। तो अनादिमत् वर्णमातृका चक्रे अकारादिभिः क्षकारान्तैः वर्णैः अक्षचक्रं भवति। तत्र षण्ढानां रीरी लरी लरी इति चतुर्णां संसृतिक्रमे वा षण्ढत्वादेव अप्रयोजकत्वेन अक्षचक्रात् निरासे धकार ईकारस्य प्रागुक्ते क्रमत्वे स्वभावेन औदासीन्येन ततो निरासे तत्र धकार ईकार धकारादीनां संसृतिक्रमेण संहृतिक्रमेण वा अकारादि क्षकारान्तानां वर्णानाम् अक्षचक्ररूपाणां मध्ये एकादशभिर्वर्णैः खण्डचक्रं भवति इति आगमस्थितिं। तत्र अक्षचक्रम्, अक्षचक्रैः षण्ढान् निराकृत्य धकारीकार इत्यादीन् व्यावृत्य एकादशभिः वर्णैः खण्डचक्रं भवति। खण्डचक्रं नाम तत्र अंशतः भवति इति आगमस्थितिम् अनुरुध्य तेषु चक्रेषु संहृतिक्रमेण स्थितेषु उपास्यत्वेन ध्येयत्वेन च कालीशक्तिम् उपविवर्णयिषुर्महाकालीं स्तौति। क्षान्त आदिकलिताक्षचक्रगो क्षान्त आदिकलिताक्षचक्रगो हि निरासकृत तद्विचारणः तद्विचारणः धी निरास्कृत तद्विचारणः खण्डचक्रौदितोऽम्बते क्रमो खण्डचक्र उदितोऽम्बते क्रमो रुद्रसङ्ख्य इह संहृतिक्रमः। रुद्रसङ्ख्यैः संग्रथिक्रमः। खण्डचक्र इत्यस्य अत्र वर्णनं वर्तते। खण्डचक्रविशेषणं, खण्डचक्र अन्यथा तु अक्षचक्रः भवति, आदिः क्षान्तः। अत्र पदव्यत्ययेन क्षान्त आदि एव आदिक्षान्तः। अक्षचक्रम् अकारम् आरभ्य क्षकारान्तं भवति, तर्हि एव अक्षचक्रम्। धीनिरासकृत तद्विचारणः, तत्र धीनिरासकृत अस्य अर्थान्तर ऊहे धीनिरासकृत तद्विचारणो धश्च ईश्च द्यौ धकार दीर्घेकारौ तयो धकार ईकारयो निरासीकृते सति तस्य विचारणम्। तो धीनिरासकृत तद्विचारणः मौमते तु अन्तःकरणावच्छिन्न धी बुद्ध्यादि प्रकाशकत्वं भवति अक्षचक्रस्य। तो धीनिरासकृत तद्विचारणः बुद्ध्यावच्छिन्न बुद्धि संभिन्न बुद्धि असंभिन्न बुद्धि निरासकृत तद्विचारणः बुद्धि असंभिन्नं चक्रं भवति खण्डचक्रं। तो ते अम्ब ते क्रमः उदितः, खण्डचक्र उदितः। तत्र बुद्ध्यादि अविच्छिन्नांशं व्यावृत्य तस्य तद् मातृकाक्षराणां भवति पश्यन्त्यां मध्यमायां परायां मातृकाक्षराणां तत् चक्रं भवति, मध्यमायां भवति खण्डचक्रम्। यः अक्षचक्रे एकादशसङ्ख्यो यः संहृतिक्रमः संहृतिक्रमानुसारेण कल्पितः क्षादीनां मकारान्तानां वर्णानां क्रम एव सम्भूतः। तत्र एकादशसङ्ख्यानां संहृतिक्रमः ये एव सञ्जिहीर्षो महाकालीरूपायाः क्रमः खण्डचक्र उदितः उक्तः तन्त्रेषु। अत्र केषाञ्चित् मते वीरावलीस्तोत्रस्य किं भवति पञ्जिका एवं पञ्जिकासु अपि एतेषां श्लोकानां विवरणं प्राप्यते। पञ्जिकाभूता खलु चिद्गगनचन्द्रिका इति केषाञ्चित् मतं वर्तते। मतान्तरे तो तत्र पञ्जिकायां यद्वा खण्डक्रमः भवति महानयप्रकाशादौ सञ्जिहीर्षोः खण्डचक्र उदितः, अस्य नाम खण्डचक्रं। खण्डचक्रे किं भवति? रील् री ल्री ल्री षण्ढान् व्यावृत्य धकार ईकारं निरस्य अन्यत् यत् किमपि अवशिष्यते। रुद्रसङ्ख्यः 11 सङ्ख्यः भवति संहृतिक्रमः। संहृतिक्रमानुसारेण कल्पितः क्षादीनाम् अकारान्तानां, क्षादीनाम् अकारान्तानां वर्णानाम् एवं क्रमः भूतः। ते तव सञ्जिहीर्षो, तत्र सञ्जिहीर्षा मकार क्षकारम् आरभ्य मकार विलोमेन तत् खण्डचक्र उदितः। तत्तन्त्रेषु अस्य खण्डचक्र इति नाम। उपास्यै साधकैर् उपास्या ध्येया च त्वं विजयसे। तत्र खण्डचक्ररूपम् एव विशेषणान्तरे प्रकारान्तरे खण्डचक्रं किं, खण्डचक्रम् अग्रे विशदायते। तत्रोपास्यं मातरं खण्डचक्रान्तर्गतं मातरं स्तौति। चतुर्थपादे संसृतिक्रमः इति पाठमाधृत्य संसृतिक्रमेण खण्डचक्रं निर्दिश्य य संसृतिक्रमेण खण्डचक्रं निर्दिशन् मातरं स्तौति। निश्चितग्रहनिदेशवर्जितो। निश्चितग्रहनिदेशवर्जितो। युक्त्ययुक्त्यतिगतो क्रमः परः। युक्त्ययुक्त्यतिगतो क्रमः परः। सत्पथोदित खगधामगः शिवे। सत्पथोदितखधामगः शिवे। खण्डचक्रविसरः तवोत्कटः। खण्डचक्रविसरस्तवोत्कटः। तव उत्कटः, अस्य पदसङ्गतिः एवं स्यात्। तव उत्कटः खण्डचक्रविसरः ईदृशः हे शिवे निश्चित ग्रहनिदेशवर्जितः। तत्र निश्चित ग्रहाणां, ग्रह इत्यादीनां यस्य निश्चित ग्रह, तत्र यत्र निश्चप्रजं यत्र देश इत्यादि निर्देशः भवति तदत्र सनिर्देशः अत्र न भवति। युक्त्ययुक्ति गतो अक्रमः परः। युक्त्याः परे, योगस्य परे, अयोगस्य परे, अयुक्तेः अपि युक्तिः अत्र अनुमानम्, अयुक्तिः शब्दः, तत्र युक्तिः शब्दानुमानाभ्यां परतरः तव खण्डचक्रः। तत्र युक्त्ययुक्ति अतिगतः क्रमः इति उक्ते सति तत्र कश्चित् युक्त्या तर्केण तत् साधयितुं न शक्यते। ये षण्ढानां षण्ढचतुष्टयस्य धकारिकारस्य व्यावर्तनं कृते सति 11 11 इति कृत्वा तस्य खण्डचक्रस्य निरूपणं कथं भवति इति युक्तिगतः अक्रमः परः। सत्पथोदित खधामगः, सत्पथः सतां पथः अर्थात आगम परंपरातः, खधामगः खः आकाश एव धाम, स्वानुभूत्यैकवेद्यत्वात् स्वध खधामगः, खधामः चिदाकाश, चित्ताकाशे चिद्गगने स्थितः यः तव खण्डचक्रस्य विसरः सः अतीव उत्कटः, अतीव तत् स तु अतीव सत्पथोदित खामग, सत्पथोदित खधामगः, सत्पथ सतां पथे सतां वर्तमानम् अनुसृत्य यत् चिद्गगनं चित्ताकाशं चिदाकाशः प्राप्यते तत्र संसारदोषेण अनालिङ्गितत्वात् संसारदोषः संसरणं तत्र न भवति। संसर विसर तत्तर्येव प्रोक्तम् अक्रमः। तत्र प्रोक्तं क्रमशून्यः, क्रमशून्ये सृष्टि इत्यादि क्रमः न भवति। अत एव तादृशी पन्थी तादृशी धामनि चिद्गगनरूपे धामनि तव चित् शिवाख्यं धाम तेजः तल्लयेन गतः प्राप्तः अतीव उत्कटं यत्तव धाम तदैव भवति किं खण्डचक्रविसरः। उत्कटस्य खण्डचक्रस्य विग्रहः। खण्डचक्रः स्पष्टं भवति न वा? जी स्वामी। खण्डचक्रः एवं भवति। एवमेव कथं भवति? अत्र कश्चित् युक्तिः स्यात्, कश्चित् तर्केण साधितव्यं। तत् व्यावर्तनाय पूर्वम् एव उक्तं युक्ति अयुक्ति अतिगतो क्रमः परः। युक्तिः प्रत्यक्षादिभ्यः शब्दप्रमाणेन और अयुक्तिः। अनुमानेन अपि यस्य यत् निर्धारयितुं दुःशक्यम् अशक्यं तादृशम् अति उत्कटं तव खण्डचक्र विसरः, तव खण्डचक्रक्रमः। शोभनं, स्पष्टं भवति न वा? स्पष्टं। ते पराम्बायाः जगद्यन्वयक्रमः, जगतस्थितिक्रमः, गुप्तिकृतसंहृतिक्रमस्य च निवर्तकः। सर्वस्मिन् जगति अणुषु महत्सु चार्थेषु संसदि अशेषजगदरक्षानुकूलां वृद्धिं प्राप्य स्थितः इति आगमसिद्धान्तानुसारेण अन्वयक्रमम् उपवर्णयन् तत्प्रतियोगितया मातरं स्तौति। यतो हि अत्र एकान्ततः शाक्तः प्रसङ्गः, अत एव चित्शक्तेरेव तद् जगज्जन्मादि हेतुः। तत्र शिवयोरेव यदा शिवार्कमणिदीपिकायाम् और शाङ्ग श्रीगण्डभाष्ये शिवयोः एव अविनाभावात् यदि शक्तेः प्रपञ्चकारणत्वम् और प्रपञ्चकारणत्वं शक्तिरेव सार्वात्म्यं, तर्हि शिवस्यपि अञ्जसा सार्वात्म्यं प्रपञ्चकारणत्वं भवति। किन्तु अत्र चितिस्वतन्त्रा विश्वसिद्धि स्वातन्त्र्येण केनापि शिवेन वा अप्रेरितेन स्वातन्त्र्येणैव विश्वसिद्धिः जगज्जन्मादिसिद्धिः हेतुत्वं भवति भगवत्याः। तत्र इति आगमसिद्धान्तानुसारेण अन्वयक्रमं प्रदर्शयन् उपवर्णयन् तत्प्रतियोगितया मातरं स्तौति। व्यक्तिमत्तदितरक्रमप्रथा। व्यक्तिमद्दितरक्रमप्रथा। गुप्तिकृत् क्षतबहिर्जगत्क्रमः। गुप्तिकृच्छतबहिर्जगत्क्रमः। निर्गताधममहार्थजृम्भितः। निर्गताधममहार्थजृम्भितः। संवृतौ जननि तेऽन्वयक्रमः। संभृतौ जननि तेऽन्वयक्रमः। अन्वयः भगवत्या अन्वयः जडाजडप्रपञ्चे भगवती प्रपञ्चं जगतीं कथम् अन्वेति, कथं व्याप्नोति, अन्वयः व्याप्तिः। तो तत्र उत्पत्ति स्थिति लय एतान् व्यक्तिमत् तदितर क्रमप्रथा, व्यक्तिमत् अभिव्यक्तिः प्रपञ्चस्य व्यक्तिः अर्थात् अभिव्यक्तिः। तत्र व्यक्तिः भवति स्फुरत्तावादे व्यक्तिरेव भवति। प्रपञ्चस्य पूर्वम् एव स्थितस्य प्रपञ्चस्य षट्त्रिंशत् तत्त्वात्मकस्य प्रपञ्चस्य व्यक्ति अभिव्यक्तिर्भवति। व्यक्तिमत् तदितरक्रमप्रथा, व्यक्तिमत् तदितर व्यक्ति व्यतिरं व्यक्तिः संवरणं, व्यक्तिः आविर्भावः और गुप्तिकृतस्य संवरः संहारः भवति। तदितरः व्यक्ति इतरक्रमः संहारः। गुप्तिकृत क्षतबहिर्जगत्क्रमः, बहिर्जगत्क्रमं व्यावृत्य गुप्तिकृत, गुप्तिः नाम गोपनं, स्थितिः स्थितिकृत्यं स्थितिक्रमः। निर्गताधम महार्थजृम्भितः, निर्गताधम निर्गिता अधम महार्थजृम्भितः, निर्गता चिद्रूपात् अधम महार्थजृम्भितः तत्र भविष्यति लघवो अधम लघवो महान्तश्चार्थश्च तेषु जृम्भितः तदनुकूलं जृम्भां वृद्धिं प्राप्य स्थितः। निर्गत अधम महार्थजृम्भितः संवृतौ, संभरणं व्याप्तिः व्यापनं, संवृतौ न संवृतं संवृतिः भवति बीजावस्थापनं। संवृतिः स्वस्मिन् कारणात्मना इदानीं प्रपञ्चः तदापि तद्वत् पञ्चकृत्यानि करोति। तत्र किं लिखितं? बीजावस्थापन प्रविलापनतस्तानि बीजावस्थानं बीजावस्थापनं भवति संभरणं। बीजरूपेण अवस्थितिर्प्रपञ्चस्य इदानीं भवति वटधान्यकणिकारूपेण। तस्मिन् अधम महार्थजृम्भितः, अधम तत्र बहिर् जगतः बहिः प्रसरः किं भवति? निर्गतः, अर्थात् तत्र न भवति। बहिर्संहृतिरूपः क्रमः तत्र न भवति। इदमपि अन्वयक्रमविशेषणम् एव। तत्र अन्वयः साधारणतया तु घटादि मृत्तिकादि कारणस्य घटे अन्वयः भवति न वा? कटकरुचक किरीटादिषु सुवर्णस्य अन्वयः भवति। तादृशः अन्वयः भगवत्या अस्मिन् न भवति। तत् कथं भवति? अन्वयक्रमात्र विशिष्टं वर्तते। व्यक्तिमत् व्यक्तिदशायां और संहारदशा, सङ्गोपनदशायां, पालनदशायां बहिर्जगत्क्रमः, बहिर्जगत्क्रमं व्यावृत्य विक्षिप्य क्षिप्य निर्गताधममहार्थजृम्भितः बहिर्मुखतया यः प्रसरः क्षुद्र तत्र लघवः महान्तश्चार्थेषु यत् जृम्भणं वर्तते। नमोर्वकीभ्यो महद्भ्यश्च तत्र अधमात् तत्र अणीयान् सं महीयान् इति यत्र ईयसुन् इति प्रत्ययस्य विवरणावसरे अत्र प्रोक्तं शिवार्गमणिदीपिकायां महार्थजृम्भितः अधमजृम्भितं जृम्भितः यत्र निर्गतः अधम नाम अणु, महार्थजृम्भितः महत्ता यत्र निर्गता संभृतौ जननि तेऽन्वयक्रमः। संभृतौ स्वस्मिन् संभृत्य तत्र बीजात्मना अवस्थापन अवस्थित यदानीं भवति जगत् बीजात्मना कारणात्मना वटधान्यकणिकारूपेण यत्र भवति अम्बिकायां स्थितः स्थितः अवस्थितः इत्येव ते अन्वयक्रमः। ये साधारणतया अन्वयक्रमः घटादिषु मृत्तिकायाः अन्वयः और आभरणादिषु सुवर्णस्य अन्वयः तद्वत् अत्र भगवत्याः अन्वयः न भवति, अत्र वैशिष्ट्यं वर्तते। श्रवणं। जी स्वामी चरण। यः श्रावण प्रत्यक्ष गोचरी भूतो द्वौ शब्दो ध्वन्यात्मक पदात्मकश्च तत्राद्यो व्यञ्जकः द्वितीयस्तु व्यङ्ग्यः। श्रवण प्रत्यक्ष गोचरो द्विप्रकारौ शब्द, एकस्तु रथघोषः भवति, समुद्रघोषः भवति, रथघोषः। इदानीं समये रथघोष इति स्थाने मोटर्यान् इत्यादीनां ये हार्न् इत्यादीनां भवति, तस्य कश्चित् अर्थः न भवति, केवलं ध्वन्यात्मकं भवति। पदात्मकः शब्दः भवति व्यङ्ग्यः, आद्यः और ध्वन्यात्मकः भवति व्यञ्जकः। तो द्वाौ उपादान शब्देषु शब्दौ शब्दविदो विदुः एको निमित्तं शब्दानाम् अपरो अर्थे प्रयुज्यते। शब्देषु द्वौ उपादानौ, उपादानशब्देषु द्वौ शब्दौ भवतः, एकः निमित्तं शब्दानां निमित्तम्, अपरः अर्थानां निमित्तम्। यदा च संहारकाले चिद्रूपे शिवशक्तिसामरस्ये विश्रमोन्मुखो भवति तदा खण्डचक्रक्रमेणैव तत्र तल्लयः न तु साक्षात् इति आगमसिद्धान्तम् उपदर्शयन् मातरं स्तौति। तत्र लयः अपि तद् भवति, तत्र एकान्ततः लयः न भवति। भूयः स्यात् प्रतिमीलनं ग्राह्य ग्राह्य तद्ग्रह विधातृ सम्भ्रमो ग्राह्य तद्ग्रह विधातृ सम्भ्रमो नादयुग्म इह विश्रमोन्मुखः नादयुग्म इह विश्रमोन्मुखः रुद्रसङ्ख्य इममत्तुमीहते रुद्रसङ्ख्य इममत्तुमीहते तावके तव मरीचिरम्बिके। तावके तव मरीचिरम्बिके। अस्य श्वः विचारः भविष्यति। तव मरीचिः मरीचयः रश्मयः यत् पुरा विजृम्भितं ते अस्य पुरा एकवारम् अस्मिन् विगतश्लोके आगतः खण्डचक्रविसरस्तवोत्कटः, चक्रस्य विसरः भवति अत्र मरीचयः, मरीचयः रश्मयः। तावके तव मरीचिः रुद्रसङ्ख्यः एकादशसङ्ख्याकः मरीचयः इमं विश्रमोन्मुखः ग्राह्य तद्ग्रहविधातृ सम्भ्रमं नादयुग्मम् इह अक्तुमीहते। तत् उभयोः शब्द व्यङ्ग्य व्यञ्जक उभयोः युगपदेव आत्मसात् कर्तुं तव मरीचयः रश्मयः उद्यता यद्वा इमम् अत्तुमीहते आत्मसात् कर्तुम् इच्छन्ति, प्रविलापयितुम् ईहते चेष्टते। ॐ नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने। ॐ नमः शिवाय सततं पञ्चकृत्यविधायिने चिदानन्दघनस्वात्मपरमार्थावभास चन् नारायण। International.